शुक्लां ब्रह्मविचारसार परमां आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीं भयदां जाड्यान्धकारापहाम् हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। अथ संज्ञाप्रकरणं नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीय प्रवेशाय लघुसिद्धान्तकौमुदीम् ऐ उड ऋलृक ए ऐ औच हयवरट लड यमङडनं झवैया घड़धस जबगडदस खफ छटत चटतव कपय्य सससर हल इति माहेश्वराणि सूत्राण्यडादि संज्ञार्थानि एषामन्त्या इतः। हकारादि स्वकार उच्चारणार्थः लण मध्ये द्वित संज्ञकः हलन्त्यम् उपदेशेन्त्यं हल इत स्यात्। उपदेश आद्योच्चारणं सूत्रे स्वदृष्टं पदं सूत्रान्तरादनुवर्तनीयं सर्वत्र अदर्शनं लोपः प्रसक्तस्यादर्शनं लोपसंज्ञं स्यात् तस्य लोपः तस्येतो लोपः स्यात्। अडाद्यो अडाद्यर्थाः आदिरन्त्येन सहेता अन्त्येनेता सहित आदिर्मध्यगानां स्वस्य च संज्ञा स्यात् यथाडीति अ इ उ वर्णानां संज्ञा एवमच हल अलित्यादयः। उकालो झरस्व दीर्घप्लूतः ओश्च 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 वहवामकाल इव कालो यस्य सोचक्रमाद हरस्व दीर्घप्लुत संज्ञः स्यात् स प्रत्येकं मुदत्तादिभेदेन त्रिधा उच्चैरुदात्तः निच्चैरनुदात्तः समाहारः स्वरितः स नवविधोऽपि प्रत्येकम् अनुनासिकत्वा ननुनासिकत्वाभ्यां द्विधा मुखनासिका वचनो अनुनासिकः मुखसहित नासिकयोच्चार्यमाणो वर्णो अनुनासिक संज्ञः स्यात्। तदित्यम् अ इ उ रि एषां वर्णानां प्रत्येकम् अष्टादश भेदाः लिरिवर्णस्य द्वादशतस्य दीर्घाभावात् एचाम् अपि द्वादशतेषां ह्रस्वाभावात् तुल्यास्य प्रयत्नं सवर्णं तालवादिस्थानम् आभ्यन्तर प्रयत्नश्चेत्ये तद्वयं यस्य येन तुल्यं तन्मिथः सवर्णसंज्ञं स्यात्। ऋलृवर्णयोर्मिथः सावर्ण्यं वाच्यम् अकूह विसर्जनीयानां कण्ठः ईचूयसानां तालु ऋटुरसाणां मूर्धा ऋतुलसानां दन्ता उपपधमानीयानामोष्ठौ यमङ्गळनानां नासिका च एदैतोः कण्ठतालु ओदैतोः कण्ठोष्ठं वकारस्य दन्तोष्ठम्। जिह्वामूल्यस्य जिह्वामूलं नासिका अनुस्वारस्य यतनो द्विधा आभ्यन्तरो बाह्यश्च आद्यः पञ्चधा स्पृष्टे खत्पृष्ठे खद्विवृत विवृत संवृत भेदात् तत्र स्पृष्टं प्रयत्नं स्पर्शानाम् इखत्सपृष्ठमन्तः स्थानाम् इखद्विवृत मुष्मडा विवृतं स्वराणां ह्रस्वस्यावरणस्य प्रयोगे संवृतं प्रक्रियादशायां तु विवृतमेव बाह्यप्रयत्नस्त्वेकादशधा विवारः संवारः
श्वासो नादो घोषो अघोषो अल्पप्राणो महाप्राण उदात्तो अनुदात्तः स्वरितश्चेति खरो विवाराः श्वासा अघोषाश्च हसः संवारा नादा घोषाश्च वर्गाणां प्रथम तृतीय पंचमा यडश्चाल्पप्राणाः वर्गाणां द्वितीय चतुर्थौ सलश्च महाप्राणाः कादयो मावसानाः स्पर्शाः यडोन्तस्थाः सल उषमाडः अचः स्वराः अहक अहख इति कखाभ्यां प्रागर्ध विसर्ग सदृशो जिह्वामूलीयः अहफ अहफ इति पफाभ्यां प्रागर्ध विसर्ग सदृश उपपधमानीयः अं अह इत्यचः परावनुस्वार विसर्गौ अडुदित सवर्णस्य च प्रत्ययः प्रतीयते विधीयत इति प्रत्ययः अविधीयमानोडुदिच्च सवर्णस्य संज्ञं स्यात् अत्रैवाण परेण णकारेण कुचुटुतुपु एते उदितः तदेवम् अ इत्यष्टादशानां संज्ञा तथेकारो कारो ऋकारस्त्रिंशतः एवं लिरिकारोऽपि एचो द्वादशानाम् अनुनासिका ननुनासिका भेदेन यबलाद्विधा तेनाननुनासिकास्ते द्वयोर्द्वयोर्संज्ञाः परः सन्निकर्षः सन्निहिता वर्णानामतिसहितः सन्निधिः संहिता संज्ञः स्यात् हलोन्तरा संयोगः अज्भिर्व्यवहिता हलः संयोगसंज्ञाः स्युः शुप्तिङ्गतं पदं सुबन्तं तिङ्गतं च पदसंज्ञं स्यात् इति संज्ञा प्रकरणम्।